तथैव। योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयति अखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम्। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। श्रूयतां देवदेवेश नारायण जगत्पते त्वदीयेनावधानेन कथयिष्ये शुभाः कथाः। नमः सर्वेभ्यः। श्रीमद्भागवत महापुराणस्य आदितः सप्तस्कन्धेषु विद्यमानान् अंशान् कथाः तत्त्वज्ञानम् अवताराः सर्वं संक्षेपेण महाकवेः महाभागवतस्य श्रीनारायणभट्टात्रिमहोदयस्य कविताभिः वयं पठितवन्तः, श्रुतवन्तः, ज्ञातवन्तः। ह्यस्तन अभ्यासे सप्तमस्कन्धान्तर्गतविषयस्य दशकद्वयम् अस्माभिः पठितं। तत्र च हिरण्यकशिपोः संहारः, प्रह्लादस्य गुणवर्णनादिकं, नरसिंहावतारः एवं विषयाः आसन्। तत्र दशलक्षणेषु यत् ऊतयः, ऊतिः इति यत् पुराणलक्षणं, तस्य विचारः सप्तमस्कन्ध कथाभिः सम्पन्नः। अग्रे मन्वन्तरम् इति कश्चन विशेषः। मन्वन्तरस्य वर्णनं पुराणस्य एकः मुख्यः अंशः। तच्च 14 संख्याकानि मन्वन्तराणि वर्तमानं वैवस्वत समुज्ञकं सप्तमं मन्वन्तरं, प्रथमं स्वायंभुव मन्वन्तरं, ततः स्वारोचिषं चाक्षुषम्, एवं 6 मन्वन्तराणि समाप्तानि। इदानीं सप्तमं मन्वन्तरं चलति। अग्रे सावर्णि मन्वन्तरम्, 8मं मन्वन्तरं, यस्य विषये वयं चण्डीपाठे आरम्भे एव पठामः। सावर्णि सूर्यतनयः यो मनुः कथ्यतेष्टमः, यः अष्टमः मनुः कथ्यते। एवं 14 मन्वन्तराणि भवन्ति।
एकैकस्य मन्वन्तरस्य कालखण्डः सुविशालः भवति। काललक्षणकथने तृतीयस्कन्धे सः सर्वोऽपि विषयः प्रतिपादितः भागवते। मन्वन्तरं तु दिव्यानां युगानाम् एकसप्ततिः इति सामान्यतया मन्वन्तरकाललक्षणं वदन्ति। तस्य अर्थः वयं जानीमः, चत्वारि युगानि, कृतयुगं, त्रेतायुगं, द्वापरयुगं, कलियुगम्। इमानि चत्वारि युगानि पुनः पुनः आगच्छन्ति गच्छन्ति च। एवं चत्वारि युगानि नाम युगचतुष्टयम्। युगचतुष्टयस्य एकसप्ततिवारं यदा आवृत्तिः भवति, नाम एकसप्तति कृतयुगानि, एकसप्ततिवारं त्रेतायुगानि, एकसप्ततिवारं द्वापरयुगानि, एकसप्ततिवारं कलियुगानि यदा पूर्णानि भवन्ति, तदा एकं मन्वन्तरं पूर्णं भवति। द्वितीयस्य नाम अग्रिमस्य मन्वन्तरस्य आरम्भः भवति। एवं चतुर्दश मन्वन्तराणाम् आहत्य, चतुर्दश मन्वन्तरेषु आहत्य इमानि चत्वारि युगानि सहस्रवारं परिभ्रमन्ति। तावान् कालः प्रजापतेः एकं दिनम् इति वदन्ति। अस्तु, तत्र मन्वन्तराणां तत्त्वं पुराणेषु वक्तव्यम् इति यः अंशः, यत्पुराणस्य लक्षणं, तत् लक्षणं व्यक्तं कर्तुम् अष्टमस्कन्धस्य आरम्भः। अस्मिन् अष्टमे स्कन्धे 24 संख्याकाः अध्यायाः सन्ति। एतेषु नैकाः कथाः सन्ति, आख्यानानि सन्ति। सामान्यतः तस्य विभजनमेवम्: आदौ गजेन्द्रमोक्षः, अनन्तरं समुद्रमथनम्, अनन्तरं वामनावतारः, अन्ते मत्स्यावतारः। अनुषंगेण अन्य अवताराः, अन्याः कथाश्च। अस्तु, एवं विधस्य अष्टमस्कन्धस्य वयम् इदानीम् आरम्भं कुर्मः। आगच्छन्तु। मन्वन्तराख्यः सद्धर्मः मन्वादिप्रतिबोधितः, लक्ष्यते अष्टमनिर्दिष्टः हरिलीलोपबृंहितः। एवं व्याख्याकाराः संक्षेपेण आरम्भं कुर्वन्ति। इदानीं वयं श्रीमन्नारायणमहाकवेः नारायणीयं संज्ञकात् काव्यात् इमं किं दशकं, षड्विंशतितमं दशकं पठामः, आरम्भं कुर्मः। यस्यायं प्रथमश्लोकः। इन्द्रद्युम्नः पाण्ड्यखण्डाधिराजः
इन्द्रद्युम्नः पाण्ड्यखण्डाधिराजः इन्द्रद्युम्नः पाण्ड्यखण्डाधिराजः त्वद्भक्तात्मा चन्दनाद्रौ कदाचित् त्वद्भक्तात्मा चन्दनाद्रौ कदाचित् त्वद्भक्तात्मा चन्दनाद्रौ कदाचित् त्वत्सेवायां मग्नधीरालुलोके त्वत्सेवायां मग्नधीरालुलोके त्वत्सेवायां मग्नधीरालुलोके नैवागस्त्यं प्राप्तमातिथ्यकामम् नैवागस्त्यं प्राप्तमातिथ्यकामम् नैवागस्त्यं प्राप्तमातिथ्यकामम् उत्तमम्। कुम्भोद्भूतः सम्भृतक्रोधभारः कुम्भोद्भूतसम्भृतक्रोधभारः कुम्भोद्भूतसम्भृतक्रोधभारः स्तब्धात्मा त्वं हस्तिभूयं भजेति स्तब्धात्मा त्वं हस्तिभूयं भजेति स्तब्धात्मा त्वं हस्तिभूयं भजेति शप्त्वाथैनं प्रत्यगात् सोऽपि लेभे शप्त्वाथैनं प्रत्यगात् सोऽपि लेभे शप्त्वाथैनं प्रत्यगात् सोऽपि लेभे हस्तीन्द्रत्वं त्वत्स्मृतिव्यक्तिधन्यम् हस्तीन्द्रत्वं त्वत्स्मृतिव्यक्तिधन्यम् हस्तीन्द्रत्वं त्वत्स्मृतिव्यक्तिधन्यम् उत्तमम्। दुग्धाम्भोधेर्मध्यभाजित्रिकूटे జానకి గారు ఉన్నారండి? జానకి కుప్పర్తి గారు. ఉన్నానండి. మళ్ళీ ఒకసారి గురుగారు ఇంకొకసారి చెప్పరు? दुग्धाम्भोधेर्मध्यभाजित्रिकूटे दुग्धाम्बोधेर्मध्यभाजित्रिकूटे दुग्धाम्भोधेर्मध्यभाजित्रिकूटे दुग्धाम्बोधेर्मध्यभाजित्रिकूटे क्रीडन् शैले यूथपोऽयं वशाभिः क्रीडन् शैले यूथपोऽयं वसाभिः क्रीडन् शैले यूथपोऽयं वसाभिः सर्वान् जन्तूनत्यवर्तिष्ठशक्त्या सर्वान् जन्तूनत्यवर्तिष्ठशक्या सर्वान् जन्तूनत्यवर्तिष्ठशक्या त्वद्भक्तानां कुत्र नोत्कर्षलाभः त्वद्भक्तानां कुत्र नोत्कर्षलाभः त्वद्भक्तानां कुत्र नोत्कर्षलाभः। उत्तमम्। स्वेन स्थेम्ना दिव्यदेहत्वशक्त्या स्वेन स्थेम्ना दिव्यदेशत्वशक्त्या देवत्वशक्त्या महोदय देशत्वशक्त्या अत्र देहत्व अस्ति दिव्यदेहत्वशक्त्या स्वेन स्थेम्ना दिव्यदेहत्वशक्त्या स्वेन स्थेम्ना दिव्यदेहत्वशक्त्या सोऽयं खेदा न प्रजानन् कदाचित् सोऽयं खेदा न प्रजानन् कदाचित् सोऽयं खेदा न प्रजानन् कदाचित् शैलप्रान्ते घर्मतान्तः सरस्याम् शैलप्रान्ते घर्मतां तस्सरस्यां शैलप्रान्ते घर्मतां तस्सरस्यां यूथैः सार्धं त्वत्प्रणुन्नोभिरेभे यूथैः सार्थं त्वत्प्रणुम्नोभिरेमे यूथैः भिरेवे भिरेमे भिरेमे यूथैः अभिरेमे सार्थं यूथैः सार्थं त्वत्प्रणुन्नोभिरेमे। उत्तमम्। अग्रे हुहुस्तावद्देवलस्यापि शापात्
हुहुस्तावद्देवलस्यापि सापात् हुहुस्तावद्देवलस्यापि सापात् ग्राहीभूतस्तज्जले वर्तमानः ग्राहीभूतस्तज्जले वर्तमानः ग्राहीभूतस्तज्जले वर्तमानः जग्राहैनं हस्तिनं पाददेशे जग्राहैनं हस्तिनं पाददेशे जग्राहैनं हस्तिनं पाददेशे शान्त्यर्थं हि श्रान्तिदोषि स्वकानाम् शान्त्यर्थं हि श्रान्तिदोषि स्वकानां शान्त्यर्थं हि श्रान्तिदोषि स्वकानाम् उत्तमम् धन्यवादः। त्वत्सेवाया वैभवात् दुर्निरोधम् त्वत्सेवाया वैभवात् दुर्निरोधम् त्वत्सेवाया वैभवात् तत्सेवाया वैभवात् दुर्निरोधम् युध्यन्तन्तं वत्सराणां सहस्रम् युध्यन्तं तं वत्सराणां सहस्रम् युध्यन्तं तं वत्सराणां सहस्रम् प्राप्ते काले त्वत्पदैकाग्र्यसिद्ध्यै प्राप्ते काले त्वत्पदैकाग्र्यसिद्ध्यै प्राप्ते काले प्राप्ते काले त्वत्पदैकाग्र्यसिद्ध्यै नक्राक्रान्तं हस्तिवीरं व्यधास्त्वम् नक्राक्रान्तं हस्तिवीर्यं व्यधास्त्वं నక్రాక్రాంతం హస్తివీర్యం వ్యధాస్త్వం. ఇక్కడ వర్యం అని ఉందండి, హస్తివర్యం అని ఉంది. హస్తివీరం వీరం వీర్యమ్మా వీరమ్మా पवन हस्तिवीरम् अथवा हस्तिवर्यम् अत्र हस्तिवर्यम् इति अस्ति गुरुजी तस्मात् वर्यं भवतु हस्तिवीरम् अथवा हस्तिवर्यम् ఓకే पाठभेदः హస్తివర్యం. आर्तिव्यक्त उत्तमम् अग्रे आर्तिव्यक्त प्राक्तन ज्ञान भक्तिः रत्नाकट्टं गारु రాధిక గారు మీరు కంటిన్యూ చేయండి ప్లీజ్. రాధిక ఉట్టుకూరు గారు. आर्तिव्यक्त प्राक्तन ज्ञान भक्तिः आर्ति व्यक्त प्रक्तन ज्ञान भक्तिः आर्ति व्यक्त प्राक्तन ज्ञान भक्तिः चण्डोत्क्षिप्तैः पुण्डरीकैः समर्चन् शुण्डोत्क्षिप्तै पुण्डरीकैः समर्चन् शुण्डोत्क्षिप्तै पुण्डरीकैः समर्चन् पूर्वाभ्यस्तं निर्विशेषात्मनिष्ठम् पूर्वाभ्यस्तं निर्विशेषात्मनिष्ठम् पूर्वाभ्यस्तं निर्विशेषात्मनिष्ठम् स्तोत्रश्रेष्ठं सोन्वगादीत् परात्मन् स्तोत्रश्रेष्ठं सोन्वगादीत् परात्मन् स्तोत्रश्रेष्ठं सोन्वगादीत् परात्मन्. उत्तमम्. నేను చేస్తానండి. कृत्वा स्तोत्रं निर्गुणस्थं समस्तं श्रुत्वा स्तोत्रं निर्गुणस्थं समस्तं श्रुत्वा स्तोत्रं निर्गुणस्थं समस्तं ब्रह्मेशाद्यैर्नाहमित्यप्रयाते ब्रह्मेशादैर्नाहमित्यप्रयाते ब्रह्मेशादैर्नाहमित्यप्रयाते सर्वात्मा त्वं भूरि कारुण्यवेगात्
सर्वात्मा त्वं भूरि कारुण्यवेगात् सर्वात्मा त्वं भूरि कारुण्यवेगात् तार्क्ष्यारूढः प्रेक्षितो पुरस्तात् साक्ष्यारूढः प्रेक्षितो भूः पुरस्तात् साक्ष्यारूढः प्रेक्षितो भूः पुरस्तात् उत्तमम्। हस्तीन्द्रन्तं हस्तपद्मेन धृत्वा हस्तीन्द्रं तं हस्तपद्मेन धृत्वा हस्तीन्द्रं तं हस्तपद्मेन धृत्वा चक्रेण त्वं नक्रवर्यं व्यदारीः चक्रेण त्वं नक्रवर्यं व्यदारीः चक्रेण त्वं नक्रवर्यं व्यदारीः गन्धर्वेऽस्मिन् मुक्तशापे सहस्ती गन्धर्वेऽस्मिन् मुक्तशापे सहस्ती गन्धर्वेऽस्मिन् मुक्तशापे सहस्ती त्वत्सारूप्यं प्राप्य देदीप्यते स्म त्वत्सारूप्यं प्राप्य देदीप्यते स्म त्वत्सारूप्यं प्राप्य देदीप्यते स्म। उत्तमम्। एतद्वृत्तं त्वाञ्च माञ्च प्रगेयो एतद्वृत्तं त्वाञ्च माञ्च प्रगेयो एतद्वृत्तं त्वाञ्च माञ्च प्रगेयो गायेत् सोऽयं भूयसे श्रेयसे स्यात् गायेत् सोऽयं भूयसे श्रेयसे स्यात् गायेत् सोऽयं भूयसे श्रेयसे स्यात् इत्युक्त्वैनं तेन सार्धं गतस्त्वम् इत्युक्त्वैनं तेन सार्धं गतस्त्वम् इत्युक्त्वैनं तेन सार्धं गतस्त्वम् धिष्ण्यं विष्णो पाहि वातालयेश धिष्ण्यं विष्णो पाहि वातालयेश धिष्ण्यं विष्णो पाहि वातालयेश। उत्तमम्। इति गजेन्द्रमोक्षवर्णनं षड्विंशं दशकम्। अथ सप्तविंशं दशकम्। दुर्वासासुरवनिताप्तदिव्यमाल्यम् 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 चक्राय स्वयमुपदाय तत्र भूयः शक्राय स्वयमुपदाय तत्र भूयः शक्राय स्वयमुपदाय तत्र भूयः नागेन्द्रप्रतिमृदिते शशापशक्रम् नागेन्द्रप्रतिमृदिते शशापशक्रम् नागेन्द्रप्रतिमृदिते शशापशक्रम् काक्षान्तिस्त्वदितरदेवतांशजानाम् काक्षान्तिस्त्वदितरदेवतांशजानाम् काक्षान्तिस्त्वदितरदेवतांशजानाम्। उत्तमम्। शापेन प्रथितजरेथ निर्जरेन्द्रे शापेन प्रथितजरेथ निर्जरेन्द्रे शापेन प्रथितजरेथ निर्जरेन्द्रे देवेष्वप्यसुरजितेषु निष्प्रभेषु देवेष्वप्यसुरजितेषु निष्प्रभेषु देवेष्वप्यसुरजितेषु निष्प्रभेषु शर्वाद्याः कमलजमेत्य सर्वदेवाः शर्वाद्याः कमलजमेत्य सर्वदेवाः शर्वाद्याः कमलजमेत्य सर्वदेवाः निर्वाणप्रभव समं भवन्तमापुः निर्वाणप्रभव समं भवन्तमापुः
निर्वाणप्रभवसमं भवन्तमापुः। उत्तमम्। ब्रह्माद्यैर्नुतमहिमा चिरं तदानीम् ब्रह्माद्यैर्नुतमहिमा चिरं तदानीं ब्रह्माद्यैर्नुतमहिमा चिरं तदानीं ब्रह्माद्यैर्नुत रेफम् ब्रह्माद्यैर्नुतमहिमा चिरं प्रदानीम् ब्रह्माद्यैर्नुतमहिमा चिरं तदानीं किं ब्रह्माद्यैर्नुतमहिमा బ్రహ్మాద్యై స్తుత అని ఉంది నూత కాదు కదా స్తుత అని ఉంది కదా పర్వాలేదండి రెండు ఒకటే కదా ఈ రెండు ఒకటి బ్రహ్మాద్యైర్నుతమహిమా చిరం తదానీం प्रादुष्यन् वरद पुरः परेण धाम्ना प्रादुष्यन् वरद पुरः परेण धाम्ना प्रादुष्यन् वरद पुरः परेण धाम्ना यकारं नास्ति वा अत्र प्रादुष्यन् इति वा प्रादुष्यन् इति वा प्रादुष्यन् इति अस्ति यकारः अस्ति तेलुगु मध्ये यकारः अस्ति महोदय पुस्तకంలో प्रादुष्यन् यकारः अस्ति संस्कृते प्रादुष्यन् इति अस्ति प्रादुष्यन् इति प्रायः स्यात् గీతా ప్రెస్ గోరఖ్పూర్ లో ష్యన్ లేదండి ప్రాతుష్యన్ అని ఉంది మరి ప్రాదుష్యన్ అని यकारः मास्तु वा अस्तु गुरुजी यकारः भवति चेत् तत् ल्यबन्तं भवति पुनः तत्र श्यन् दुष्यन् इति कथं पुनः एकवारं वदतु गुरुजी प्रादुष्यन् वरद पुरः परेण धाम्ना प्रादुष्यन् वरद पुरः परेण धाम्ना प्रादुष्यन् वरद पुरः परेण धाम्ना हे देवादितिजकुलैर्विधाय सन्धिम् हे देवादितिजकुलैर्विधाय सन्धिम् हे देवादितिजकुलैर्विधाय सन्धिम् पीयूषं परिमथतेति पर्यशास्त्वम् पीयूषं परिमथतेति पर्यशास्त्वम् पीयूषं परिमथतेति पर्यशास्त्वम् उत्तमम् सन्धानं कृतवति दानवैः सुरौघे सन्धानं कृतवति दानवैः सुरौघे सन्धानं कृतवति दानवैः सुरौघे मन्थानं नयति मदेन मन्दराद्रिम् मन्थानं नयति मदेन मन्दराद्रिम् मन्थानं नयति मदेन मन्दराद्रिम् भ्रष्टेऽस्मिन् वरदमिवोद्वहन् खगेन्द्रे भ्रष्टेऽस्मिन् वरदमिवोद्वहन् खगेन्द्रे भ्रष्टेऽस्मिन् वरदमिवोद्वहन् खगेन्द्रे वरद इति अस्ति वा बदर बदर इति अस्ति महोदय तदेव बदर भ्रष्टेऽस्मिन् बदरमिवोद्वहन् खगेन्द्रे भ्रष्टेऽस्मिन् बदरमिवोद्वहन् खगेन्द्रे भ्रष्टेऽस्मिन् बदरमिवोद्वहन् खगेन्द्रे सद्यस्त्वं विनिहितवान् पयः पयोधौ सद्यस्त्वं विनिहितवान् पयः पयोधौ सद्यस्त्वं विनिहितवान् पयः पयोधौ उत्तमम् आधाय द्रुतमथ वासुकिं वरत्राम् आधाय द्रुतमधवासुकिं वरत्राम् आधाय द्रुतमधवासुकिं वरत्राम् पाथोधौ विनिहित सर्वबीजजाले पाथोधौ विनिहित सर्वबीजजाले पाथोधौ विनिहित सर्वबीजजाले
प्रारब्धे मथन विधौ सुरासुरैस्तैः प्रारब्धे मदन विधौ सुरासुरैस्त्रैः प्रारब्धे मदन विधौ सुरैस्त्रैः व्याजात्वं भुजगमुखे करोऽसुरारीन् व्याजात्वं भुजगमुखे करोऽसुरारीन् व्याजात् त्वं भुजगमुखे करोऽसुरारीन् उत्तमम्। क्षुब्धाद्रौ क्षुभितजलोदरे तदानीम् ఒక్క నిమిషం కొంచెం స్క్రీన్ కరెక్ట్ గా సేవ్. క్షుబ్ధాద్రౌ క్షుభిత జలోదరే తదానీం క్షుబ్ధాద్రౌ క్షుభిత జలోదరే తదానీం दुग्धाब्धौ गुरुतर भारतो निमग्ने దుగ్ధాబ్ధౌ గురుతర భారతో నిమగ్నే దుగ్ధాబ్ధౌ గురుతర భారతో నిమగ్నే देवेषु व्यथिततमेषु तत्प्रियैषी దేవేషు వ్యథితతమేషు తత్ప్రియైషీ దేవేషు వ్యథితతమేషు తత్ప్రియైషీ प्राणैषीः कमठतनुं कठोरपृष्ठाम् ప్రాణైషీః కమటతనుం కఠోరపృష్ఠాం ప్రాణైషీః కమటతనుం కఠోరపృష్ఠాం. उत्तमम्। वज्रातिस्थिरतरकर्परेण विष्णो वज्रातिस्थिरतरकर्परेण विष्णो वज्रातिस्थिरतरकर्परेण विष्णो विस्तारात् परिगतलक्षयोजनेन विस्तारात् परिगतलक्षयोजनेन विस्तारात् परिगतलक्षयोजनेन अम्भोधेः कुहरगतेन वर्ष्मणा त्वम् अम्भोधे कुहरगतेन वर्ष्मणा त्वम् अम्भोधे कुहरगतेन वर्ष्मणा त्वम् निर्मग्नं क्षितिधरनाथ मुन्निनेथ निर्मग्नं क्षितिधरनाथमुन्निनेथ निर्मग्नं क्षितिधरनाथमुन्निनेथ उन्मग्ने झटिति तदा धराधरेन्द्रे उन्मग्ने झटिति तदा धराधरेन्द्रे उन्मग्ने झटिति तदा धराधरेन्द्रे निर्मेथुर्दृढमिह सम्मदेन सर्वे निर्मेधुर्दृढमिह सम्मधेन सर्वे निर्मेधुर्दृढमिह सम्मधेन सर्वे आविश्यद्वितयगणेऽपि सर्पराजे आविश्यद्वितयगणेऽपि सर्पराजे आविश्यद्वितीयगणेऽपि सर्पराजे वैवश्यं परिशमयन्नविवृधस्तान् वैवश्यं परिशमयन् नवीवृधस्तान् वैशव्यं वैवश्यं परिशमयन् नवीवृधस्तान् वैवश्यं परिशमयन्नविवृधस्तान् वैवश्यं परिशयन्नविवृधस्तान् परिशमयन्नविवृधस्तान् उत्तमम्। उद्दामभ्रमणजवोन्नमद्गिरीन्द्र జానకి గారు
ఒక్క నిమిషం అండి. ఒక్క నిమిషం అండి, ఇదేదో మధ్యలో కాల్ వస్తుంది, అది కట్ వద్దులండి చేస్తున్నాను. మీరు కట్ చేశాను. ఓకే, అంటే స్క్రీన్ కట్ అయిపోతుంది. యా, చెప్పండి సార్. ఉద్దామ భ్రమణ జవోన్నమద్గిరీంద్ర ఉద్ధామ భ్రమణ జవోన్నమద్గిరీంద్ర ఉద్ధామ భ్రమణ జవోన్నమద్గిరీంద్ర. దామ కాదు, ఉద్దామ. ఉద్దామ ఉద్ధామ భ్రమణ జవో మహాప్రాణం లేదు, ఉద్దామ కాదు, ఉద్దామ. ఉద్ధామ భ్రమణ ఉద్దామ కాదండి, ఉద్దామ. ఉద్దామ మహాప్రాణం లేదు అక్కడ. ఓకే ఓకే, ఉద్దామ. ఓకే, ఉద్దామ భ్రమణ జవోన్నమద్గిరీంద్ర ఉద్దామ భ్రమణ జవోన్నమద్గిరీంద్ర. న్యస్తైకస్థిరతరహస్త పంకజం త్వాం న్యస్తైకస్థిరతరహస్త పంకజం త్వాం న్యస్తైకస్థిరతరహస్త పంకజం త్వాం. అభ్రాంతే విధిగిరిషాదయ ప్రమోదాత్ అభ్రాంతే విధిగిరిసాదయ ప్రమోదాత్ అభ్రాంతే విధిగిరిసాదయ ప్రమోదాత్. ఉద్భ్రాంత నునువురుపాత్త పుష్పవర్షాః ఉద్భ్రాంత నునువురుపాత్త పుష్పవర్షాః ఉద్భ్రాంత నునువురుపాత్త పుష్పవర్షాః. నారాయణ, ఉత్తమం ఉత్తమం. నునువుః ఉపాత్త పుష్పవర్షాః. దైత్యౌఘే భుజగముఖానిలేన తప్తే दैत्यौघे भुजगमुखानिलेन तप्ते दैत्यौघे भुजगमुखानिलेन तप्ते तेनैव त्रिदशकुलेऽपि किञ्चिदार्ते तेनैव त्रिदशकुलेऽपि किञ्चिदार्ते तेनैव त्रिदशकुलेऽपि किञ्चिदार्ते. कारुण्यात्तव किल देववारिवाहाः कारुण्यात् तव किल देववारिवाहाः कारुण्यात् तव किल देववारिवाहाः. प्रावर्षन्नमरगणान्न दैत्यसङ्घान् प्रावर्षन्नमरगणान्न दैत्यसङ्घान् प्रावर्षन्नमरगणान्न दैत्यसङ्घान्. उत्तमम्. उद्भ्राम्यद्बहुतिमिनक्रचक्रवाले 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 तत्राब्धौ चिरमथितेऽपि निर्विकारे तत्राब्धौ चिरमधितेऽपि निर्विकारे तत्राब्धौ चिरमधितेऽपि निर्विकारे. एकस्त्वं करयुगकृष्णसर्पराजः एकस्त्वं करयुगकृष्णसर्पराजः एकस्त्वं करयुगकृष्णसर्पराजः. संव्राजन् पवनपुरेश पाहि रोगात् सम्राजन् पवनपुरे स पाहि रोगात् सम्राजन् पवनपुरे स पाहि रोगात्. उत्तमम्. इति 27 दशकम् अथ 28 दशकम्. गरलं तरलानलं पुरस्तात् गरलं तरालानलं पुरस्तात् गरलं तरलानलं पुरस्तात् जलधेरुद्विजगालकालकूटम् जलधेरुद्विजगालकालकूटम् जलधेरुद्विजगालकालकूटम्. अमरस्तुतिवादमोदनिघ्नः
अमरस्तुतिवादमोदनिघ्नः अमरस्तुतिवादमोदनिघ्नः गिरिशस्तन्निपपौ भवत्प्रियार्थम् గిరిశస్తన్నిపపౌ ఒక్కసారి మళ్ళీ చెప్పరండి. అంతే, సరిగ్గానే ఉంది. భవత్ప్రియార్థం అంతే. గిరిశస్తన్నివపౌ భవత్ప్రియార్థం గిరిశస్తన్నిపపౌ భవత్ప్రియార్థం. ఉత్తమం. విమథత్సు సురాసురేషు జాతాః. రత్న గారు విమథత్సు సురాసురేషు జాతాః. विमथत्सु सुरासुरेषु जाताः विमथत्सु सुरासुरेषु जाताः సురభిస్తాం ఋషిషు న్యధాస్త్రిధామన్. सुरभिस्तामृषिषु न्यधास्त्रिधामन् सुरभिस्तामृषिषु न्यधास्त्रिधामन्. అయరత్నమభూదథే భరత్నం. हयरत्नमभूदधे भरत्नम् हयरत्नमभूदधे भरत्नम्. ద్యుతరుశ్చాప్సరసః సురేషు తాని. द्युतरुश्चाप्सरसः सुरेषु तानि द्युतरुश्चाप्सरसः सुरेषु तानि. ఉత్తమం. జగదీశ భవత్పరా తదానీం. జగదీశ భవత్పరా తదానీం. జగదీశ భవత్పరా తదానీం. కమనీయా కమలా బభూవ దేవి. కమనీయా కమలా బభూవ దేవి. కమనీయా కమలా బభూవ దేవి. అమలామవలోక్యయాం విలోలః. అమలామవలోక్యయాం విలోలః. అమలామవలోక్యయాం విలోలః. సకలోపి స్పృహయాం బభూవ లోకః. సకలోపి స్పృహయాం బభూవ లోకః. సకలోపి స్పృహయాం బభూవ లోకః. ఉత్తమం. త్వయి దత్తహృదే తదైవ దేవ్యై. त्वयि दत्तहृदे तदैव देव्यै त्वयि दत्तहृदे तदैव देव्यै. త్రిదశేంద్రో మణిపీఠికాం వ్యతారీత్. त्रिदशेन्द्रो मणिपीठिकां व्यतारीत् त्रिदशेन्द्रो मणिपीठिकां व्यतारीत्. सकलोपहृताभिषेचनीयैः. सकलोपहृताभिषेचनीयैः सकलोपहृताभिषेचनीयैः. ऋषयस्तां श्रुतिगीर्भिरभ्यषिञ्चन्. ऋषयस्तां श्रुतिगीर्भिरभ्यषिञ्चन् ऋषयस्तां श्रुतिगीर्भिरभ्यषिञ्चन्. उत्तमम्. अभिषेकजलानुपातिमुग्ध. अभिषेकजलानुपातिमुग्ध अभिषेकजलानुपातिमुग्ध. त्वदपाङ्गैरवभूषिताङ्गवल्लीम्. त्वदपाङ्गैरवभूषिताङ्गवल्लीम् त्वदपाङ्गैरवभूषिताङ्गवल्लीम्. मणिकुण्डलपीतचेलहार. मणिकुण्डलपीतचेलहार मणिकुण्डलपीतचेलहार मणिकुण्डलपीतचेलहार. प्रमुखैस्ताममरादयोन्वभूषन्.
प्रमुखैस्ताममरादयोन्वभूषन् प्रमुखैस्ताममरादयोन्वभूषन् उत्तमम्। वर्णस्रजमात्तभृङ्गनादाम् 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 दधती सा कुचकुम्भमन्दयाना दधती सा कुचकुम्भमन्दयान दधती सा कुचकुम्भमन्दयान पदसिञ्जितमञ्जुनूपुरा त्वाम् पदसिञ्जितमञ्जुनूपुरा त्वाम् पदसिञ्जितमञ्जुनूपुरा त्वाम् कलितव्रीलविलासमाससाद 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 उत्तमम्। गिरिशद्रुहिणादि सर्वदेवान् गिरिशद्रुहिणादि सर्वदेवान् गिरिशद्रुहिणादि सर्वदेवान् गुणभाजोऽप्यविमुक्तदोषलेशान् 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 अवमृश्य सदैव सर्वरम्ये अवमृश्य सदैव सर्वरम्ये अवमृश्य सदैव सर्वरम्ये निहिता त्वय्यनयापि दिव्यमाला निहिता त्वय्यनयापि दिव्यमाला निहिता त्वय्यनयापि दिव्यमाला उत्तमम्। पुरसा तरसा ममानिथैनाम् पुरसा तरसा ममानिथैनाम् पुरसा तरसा ममानिथैनाम् पुरसा तरसा ममानिथैनाम् भुवनानां जननीम् अनन्यभावाम् भुवनानां जननीम् अनन्यभावाम् भुवनानां जननीम् अनन्यभावाम् वधुरो विलसत्तदीक्षणश्री त्वदुरो विलसत्तदीक्षणश्री त्वदुरो विलसत्तदीक्षणश्री परिवृष्ट्या परिपुष्टमास विश्वम् परिवृष्ट्य परिपृष्टमास विश्वम् परिवृष्ट्य परिपुष्टमास विश्वम् उत्तमम्। अतिमोहनविभ्रमा तदानीम् अतिमोहनविभ्रमा तदानीम् अतिमोहनविभ्रमा तदानीम् मदयन्ती खलु वारुणी निरागात् मदयन्ती खलु वारुणी निरागात् मदयन्ती खलु वारुणी निरागात् तमसः पदवी मदास्त्वमेनाम् तमसः पदवी मदास्त्वमेनाम् तमसः पदवी मदास्त्वमेनाम् अतिसम्माननया महासुरेभ्यः अतिसम्माननया महासुरेभ्यः अतिसम्माननया महासुरेभ्यः तरुणाम्बुदसुन्दरस्तदा त्वम् तरुणाम्बुदसुन्दरस्तदा त्वं तरुणाम्बुदसुन्दरस्तदा त्वं ननु धन्वन्तरि रुत्थितोऽम्बुराशेः ननु धन्वन्तरीरुत्थितोऽम्बुरासे ननु धन्वन्तरीरुत्थितोऽम्बुरासे
धन्वन्तरि रुत्थितोऽम्बुराशेः अमृतं कलशे वहन् कराभ्याम् अमृतं कलसे वहन् कराभ्याम् अमृतं कलसे वहन् कराभ्याम् कलशे अखिलार्तिं हर मारुतालयेश అఖిలార్తి ఒకసారి చెప్పరా అండి. अखिलार्तिं हर मारुतालयेश అఖిలార్తిం హర మారుతాలయేస అఖిలార్తిం హర మారుతాలయేస. इति अमृतमथनवर्णनम् 28 दशकम्. कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि. ओम तत्सत्. प्रथम दशके गजेन्द्र मोक्षस्य कथा, द्वितीय दशके समुद्रमथनस्य वर्णनं, तत्रैव कूर्मावतारः, तृतीय दशके समुद्रात् उत्पन्नानि 14 रत्नानि, तेषां प्रकाशः. कानि तानि रत्नानि इत्युक्तौ लक्ष्मीः कौस्तुभपारिजातकसुरा धन्वन्तरिश्चन्द्रमाः गावः कामदुघाः सुरेश्वरगजः रम्भादिदेवाङ्गनाः अश्वः सप्तमुखो विषं हरिधनुः शङ्खो मृतं चाम्बुधेः रत्नानीह 14. तेषु प्रायः सर्वरत्नानां अस्मिन् दशके समाप्तं. विशिष्य भगवत्याः महालक्ष्म्याः आविर्भावः, सा भगवन्तं श्रीमन्नारायणं वृणोति, तस्य कंठे वरमालां निदधाति. अन्ते भगवान् धन्वन्तरि रूपेण आविर्भूय यदर्थं समुद्रमथनम् आरब्धं तदमृतं कलशे स्वीकृत्य तत् कलशं हस्ते गृहीत्वा आविर्बभूव. एतावान् विषयः अद्य पठितेषु 3 दशकेषु संपन्नः. अग्रिमे वासरे वयम् अवशिष्ट समुद्रमथनान्तर्गतान् अंशान् तथैव अष्टमस्कन्धीयान् अन्यान् अंशान्, येषु मुख्यतः मन्वन्तराणां नामनिर्देशादिकं, बले साम्राज्यं, बलेः यज्ञः, तत्र वामनरूपेण भगवतः आगमनं, तत्र तां कथाम्, अन्ते च मत्स्यावतारकथाम्, एतत् सर्वम् आगामिनि अग्रिमे सप्ताहे वयं बुधगुरुवासरयोः पठामः. तावत्पर्यन्तं शुभमस्तु. शुभरात्रिः. धन्यवादाः. नमो नमः.